अथ अकायस्थलम् औपचारिक देहित्वात् औपचारिक देहित्वात् जगदात्मत्वभावनात् जगदात्मत्वभावनात् माया सम्बन्धराहित्यात् माया सम्बन्ध अकायो हि परस्मृतः अकायो हि परस्मृतः परस्य देहयोगेऽपि परस्य देहयोगेऽपि न देहाश्रय देहा विक्रिया न देह श्रय विक्रिया शिवस्येव यतस्तस्मात् शिवस्येव यतस्तस्मात् अकायोऽयम् प्रकीर्तितः अकायोऽयम् प्रकीर्तितः परलिङ्गे विलीनस्य परलिङ्गे विलीनस्य परमानन्दचिन्मये परमानन्दचिन्मये कुतो देहेन सम्बन्धो कुतो देहेन सम्बन्धो देहि देहिवद्भासनम् भ्रमः देहिवद्भासनम् भ्रमः देहाभिमानहीनस्य देहाभिमानहीनस्य शिवभावे स्थितात्मनः शिवभावे स्थितात्मनः जगदे तच्छरीरं स्यात् जगदे तच्छरीरं स्यात् देहेनैकेन काव्यथा देहेनैकेन काव्यथा शिवज्ञानैकनिष्ठस्य शिवज्ञानैकनिष्ठस्य नाहङ्कार भव भ्रमः नाहङ्कार भव भ्रमः न चेन्द्रियभवम् दुःखं न चेन्द्रियभवम् धुःखम् त्यक् तदेहाभिमानिनः त्यक्तदेहाभिमानिनः न मनुष्यो न देवोऽहम् न मनुष्यो न देवोऽहम् न देवो यक्षो नैव राक्षसः न यक्षो नैव सः शिवोऽहमिति यो बुद्ध्यात् शिवोऽहमिति यो बुद्ध्यात् तस्य किं देह कर्मणा तस्य किं देह कर्मणा इति अकायस्थलम्